अथ 44 सर्गः। विशेषेण तु सुग्रीवो हनूमत्यर्थमुक्तवान् स हि तस्मिन् हरिश्रेष्ठे निश्चितार्थोऽर्थसाधने अब्रवीच्च हनूमन्तम् विक्रान्तमनिलात्मजम् सुग्रीवः परमप्रीतः प्रभुः सर्ववनौकसाम् न भूमौ नान्तरिक्षे वा नाम्बरेणामरालये नाप्सु वागतिभङ्गम् ते पश्यामि हरिपुङ्गवा सासुराः सह गन्धर्वाः सनागनरदेवताः विदिताः सर्वलोकास्ते ससागरधराधराः गतिर्वेगश्च तेजश्च लाघवम् च महाकपे ऋतुस्ते सदृशम् वीरमारुतस्य महौजसः तेजसा वापि ते भूतम् न समम् भुवि विद्यते तद्यथा लभ्यते सीता तत्त्वमेवानुचिन्तय त्वय्येव हनुमन्नस्ति बलम् बुद्धिः पराक्रमः देशकालानुवृत्तिश्च नयश्च नय पण्डिता ततः कार्यसमासङ्गमवगम्य हनूमती विदित्वा हनुमन्तम् च चिन्तयामास राघवः सर्वथा निश्चितार्थोऽयम् हनूमतिहरीश्वरः निश्चितार्थतरश्चापि हनूमान् कार्यसाधने तदेवम् प्रस्थितस्यास्य परिज्ञातस्य कर्मभिः भर्त्रा परिगृहीतस्य ध्रुवः कार्यफलोदयः तम् समीक्ष्य महातेजा व्यवसायोत्तरम् हरिम् कृतार्थ इव सम्भृष्टः प्रहृष्टेन्द्रियमानसः ददौ तस्य ततः प्रीतः स्वनामाङ्कोपशोभितम् अङ्गुलीयमभिज्ञानम् राजपुत्र्याः परन्तपः अनेन त्वाम् हरिश्रेष्ठचिह्नेन जनकात्मजा मत्सकाशादनुप्राप्तमनुद्विग्नानुपश्यति व्यवसायश्च ते वीरसत्त्वयुक्तश्च विक्रमः सुग्रीवस्य च सन्देशः सिद्धिम् कथयतीव मे स तद्गृह्य हरिश्रेष्ठः कृत्वा मूर्ध्निकृताञ्जलिः वन्दित्वा चरणौ चैव प्रस्थितः प्लवगर्षभः स तत्प्रकर्षन् हरिणाम् महद्बलम् बभूव वीरः पवनात्मजः कपिः गताम्बुदेव्योम्नि विशुद्धमण्डलः शशीवनक्षत्रगणोपशोभितः अतिबलबलमाश्रितस्तवाहम् हरिवरविक्रम विक्रमैरणल्पैः पवनसुत यथाधिगम्यते सा जनकसुता हनुमंस्तथा कुरुष्व। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 44 सर्गः।